इदं न मम ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं सवित्रे इदं न मम ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा सवित्रे इदं न मम ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं सवित्रे इदं न मम गायत्री सहित सरस्वती होमम् ओम प्रणो देवी सरस्वती पादे विरुवाचिनीवती दीनामवित्र्यावतु स्वाहा इदं सरस्वत्याये इदं नमः ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा सवित्रे इदं नमः ओम सुतानां चेतन्ति सुमतीनां यज्ञं ददे सरस्वती स्वाहा सवित्याये इदं नमः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं सवित्रे इदं नमः मेधां देवगणाः पितरक्षोपासते ममद्य मेधाविनं कुरु स्वाहा सरस्वत्यायै इदं नमः भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा